श्रीमते रामानुजाय नमः। श्रीमते निगमान्तमहादेशिकाय नमः। श्रीशैलेशाष्टकं सौम्यजाम्रान्तयोगीन्द्रचरणाम्बुज षट्पदं देवराजगुरुं वन्दे दिव्यज्ञानप्रदं शुभं श्रेषः श्रीमानजनि हि पुरा सौम्यजामातृयोगी भोगीभूतस्तदनु भगवान् राघवस्यानुजन्मा भूत्वा भव्यो वरवरमुनिर्भूयसा भासमानः रक्षत्वस्मान् रघुकुलपतेरास्थितो भद्रपीठं श्रोतुं द्राविडवेदभूरिविवृतं संयोपयन्तुर्मुनेः उत्कण्ठास्ति ममैन मानयत तं तार्चाश्रयं मण्डपम् आविश्यार्च कमूचिवानिति मुदा निःशेष लोकान्वितः रङ्गी वत्सरमेकमेव मशृणोत् व्यक्तं यथोक्तक्रमात् श्रीभूभ्यां रङ्गनाथे षट्जिदुपनिषद् व्याक्रियां श्रोतुकामं शेषः सन्तोषयिष्यन् वरवरमुनितां प्राप्य यो वर्ततेऽग्रे काषाय श्रीतुलस्याम्बुज मणिसुशिखाय ज्ञसूत्रत्रिगण्डैः भान्तं शुभ्रोर्ध्रपुण्ड्रं स्मर हृदय सदा कोशमुद्याङ्कहस्तं कृपया परया स रङ्गनाट् महिमानं महतां प्रकाशयन् लुलुबे स्वयमेव चेतसा वरयोगी प्रवरस्य शिष्यताम् समाप्तौ ग्रन्थस्य प्रतितविविधोपायनचये परं सज्जीभूते वरवरमुनेरङ्किसविदे हठाद्वालः कश्चित् कुत इति निरस्तोऽप्युपगतः जगौ रङ्गेशाख्यः परिणतचतुर्हायन इदं श्रीमान् रङ्गेश्वरो यदुकुलवरवचो भाष्य सारार्थजातं श्रुत्वा संयोपयन्ता मुनिवरचरणे छात्रभावं प्रपन्नः श्रीशैलेशेति पद्मं खगपतिनिलये मण्डपे तत्समाप्तौ उक्त्वा ध्येतव्यमेतत् निखिल निजगृहेष्वादिशत् तदादौ वेदादौ पूर्वमुक्त्वा हरिरिति सुजनो वक्ति पश्चाद्यतोऽपि त्येवं वक्तव्यमेतदुकुलधरवचोऽनुश्रवारम्भकाले श्रीशैलसेति पद्मं प्रथमममत सतां सम्प्रदायैकनिष्ठैः लक्ष्मीनाथेति पद्यं स्वयमिति भगवानादिश रङ्गनाथः यद्वक्तुं न युक्तं प्रणवहरिपदाभ्यन्तरेण्यत् पदं तत् कृष्णेत् एतत् कदाचित् मुनिशतवचनैर्वैदिकैर्ब्रह्मानिष्ठैः तद्वद्रङ्गे शबकैः शमदमनियतैः साधुभिस्तत्त्वविद्भिः वक्तुं युक्तं न मध्ये सपदि नियतयोरेतयो पद्यमन्यत् षटरिपुरेक एव कमलापतिदिव्यकविः मधुरकविर्यथा च षट्जिन्मुनिमुख्यकविः यतिकुलपुङ्गवस्य भुवि रङ्गसुधाकविराट् वरवरयोगिनो वरदराजकविश्च तथा इति श्रीशैलेशाष्टकं समाप्तम्।